अथाष्टमः सर्गः। परितुष्टस्तु सुग्रीवस्तेन वाक्येन हर्षितः लक्ष्मणस्याग्रजम् शूरमिदम् वचनमब्रवीत्। सर्वथाहमनुग्राह्यो देवतानाम् न संशयः। उपपन्नो गुणोपेतः सखायस्य भवान् मम। शक्यम् खलु भवेद्रामसहायेन त्वया नघा। सुरराज्यमपि प्राप्तुम् स्वराज्यम् किमुत प्रभो। सोऽहम् सभाज्यो बन्धूनाम् सुहृदाम् चैव राघव। यस्याग्निसाक्षिकम् मित्रम् लब्धम् राघववंशजम्। अहमप्यनुरूपस्ते वयस्यो ज्ञास्यसे शनैः। न तु वक्तुम् समर्थोऽहम् त्वयि आत्मगतान् गुणान्। महात्मनाम् तु भूयिष्ठम् त्वद्विधानाम् कृतात्मनाम्। निश्चला भवति प्रीतिर्धैर्यमात्मवताम् वरा। रजतम् वा सुवर्णम् वा शुभान्याभरणानि च अविभक्तानि साधूनामवगच्छन्ति साधवः। आढ्यो वापि दरिद्रो वा दुःखितः सुखितोऽपि वा। निर्दोषश्च सदोषश्च वयस्यः परमागतिः। धनत्यागः सुखत्यागो देशत्यागोऽपि वा नघा। वयस्यार्थे प्रवर्तन्ते स्नेहम् दृष्ट्वा तथाविधम्। तत्तथेत्यब्रवीद्रामः सुग्रीवम् प्रियवादिनम्। लक्ष्मणस्याग्रतो लक्ष्म्या वासवस्येव धीमतः। ततो रामम् स्थितम् दृष्ट्वा लक्ष्मणम् च महाबलम्। सुग्रीवः सर्वतश्चक्षुर्वने लोलमपातयत्। सददर्श ततः सालमविदूरे हरीश्वरः। सुपुष्पमीषत्पत्राढ्यम् भ्रमरैरुपशोभितम्। तस्यैकाम् पर्णबहुलाम् शाखाम् भङ्क्त्वा सुशोभिताम्। रामस्यास्तीर्य सुग्रीवो निशसादस राघवः। तावासीनौ ततो दृष्ट्वा हनूमानपि लक्ष्मणम्। शालशाखाम् समुत्पाट्य विनीतमुपवेशयत्। सुखोपविष्टम् रामम् तु प्रसन्नमुदधिम् यथा। सालपुष्पावसङ्कीर्णे तस्मिन् गिरिवरोत्तमे। ततः प्रहृष्टः सुग्रीवः श्लक्ष्णया शुभया गिरा। उवाच प्रणयाद्रामम् हर्षव्याकुलिताक्षरम्। अहम् विनिकृतो भ्रात्रा चराम्येष भयार्दितः। ऋष्यमूकम् गिरिवरम् हृतभार्यः सुदुःखितः। सोऽहम् त्रस्तो भये मग्नो वने सम्भ्रान्तचेतनः। वालिना निकृतो भ्रात्रा कृतवैरश्च राघव। वालिनो मे भयार्तस्य सर्वलोकाभयङ्करा। ममापि त्वमनाथस्य प्रसादम् कर्तुमर्हसि। एवमुक्तस्तु तेजस्वी धर्मज्ञो धर्मवत्सलः। प्रत्युवाच स काकुत्स्थः सुग्रीवम् प्रहसन्निव। उपकारफलम् मित्रमपकारोरिलक्षणम्। अद्यैव तम् वधिष्यामि तव भार्यापहारिणम्। इमे हि मे महाभागपत्रिणस्तिग्मतेजसः। कार्तिकेयवनोद्धूताः शराहेम विभूषिताः। कङ्कपत्रपरिच्छन्ना महेन्द्राशनिसन्निभाः। सुपर्वाणः सुतीक्ष्णाग्राः सरोषा भुजगा इव। वालिसंयममित्रम् ते भ्रातरम् कृतकिल्बिषम्। शरैर्विनिहतम् पश्य विकीर्णमिव पर्वतम्। राघवस्य वचः श्रुत्वा सुग्रीवो वाहिनीपतिः। प्रहर्षमतुलम् लेभे साधु साध्विति चाब्रवीत्। रामशोकाभिभूतोऽहम् शोकार्तानाम् भवान् गतिः। वयस्य इति कृत्वा हि त्वय्यहम् परिदेवये। त्वम् हि पाणिप्रदानेन वयस्यो मेऽग्निसाक्षिकम्। कृतः प्राणैर्बहुमतः सत्येन च शपाम्यहम्। वयस्य इति कृत्वा च विस्रब्धः प्रवदाम्यहम्। दुःखमन्तर्गतम् तन्मे मनोहरति नित्यशः। एतावदुक्त्वा वचनम् बाष्पदूषितलोचनः। बाष्पदूषितया वाचा नोच्चैः शक्नोति भाषितुम्। बाष्पवेगम् तु सहसा नदीवेगमिवागतम्। धारयामास धैर्येण सुग्रीवो रामसन्निधौ। स निगृह्यतु तम् बाष्पम् प्रमृज्य नयने शुभे। विनिश्वस्य च तेजस्वी राघवम् पुनरूचिवान्।
पुराहम् वालिना रामराज्यात् स्वादवरोपितः परुषाणि च संश्राव्य निर्धूतोऽस्मि बलीयसा हृता भार्या च मेतेन प्राणेभ्योऽपि गरीयसी सुहृदश्च मदीया ये संयता बन्धनेषु ते यत्नवांश्च स दुष्टात्मा मद्विनाशाय राघव बहुशस्तत्प्रयुक्ताश्च वानरा निहता मया शङ्कया त्वेतयाहम् च दृष्ट्वा त्वामपि राघव नोपसर्पाम्यहम् भीतो भये सर्वे हि बिभ्यति केवलम् हि सहाया मे हनुमत्प्रमुखास्त्विमे अतोऽहम् धारयाम् यद्य प्राणान् कृच्छ्रगतोऽपि सन् एते हि कपयः स्निग्धा माम् रक्षन्ति समन्ततः सह गच्छन्ति गन्तव्ये नित्यम् तिष्ठन्ति चास्थिते सङ्क्षेपस्त्वेष मे राम किमुत्वा विस्तरम् हिते समे ज्येष्ठो रिपुर्भ्राता वाली विश्रुतपौरुषः तद्विनाशेऽपि मे दुःखम् प्रमृष्टम् स्यादनन्तरम् सुखम् मे जीवितम् चैव तद्विनाशनिबन्धनम् एष मे रामशोकान्तः शोकार्तेन निवेदितः दुःखितः सुखितो वापि सख्युर्नित्यम् सखा गतिः श्रुत्वैतच्च वचो रामः सुग्रीवमिदमब्रवीत् किन्निमित्तमभूद्वैरम् श्रोतुमिच्छामि तत्त्वतः सुखम् हि कारणम् श्रुत्वा वैरस्य तव वानर आनन्तर्याद्विधास्यामि सम्प्रधार्य बलाबलम् बलवान् हि ममामर्षः श्रुत्वा त्वामवमानितम् वर्धते हृदयोत्कम्पी प्रावृड्वेग इवाम्भसः हृष्टः कथय विस्रब्धो यावदारोप्यते धनुः सृष्टश्च हि मया बाणो निरस्तश्च रिपुस्तव एवमुक्तस्तु सुग्रीवः काकुत्स्थेन महात्मना प्रहर्षमतुलम् लेभे चतुर्भिः सह वानरैः ततः प्रहृष्टवदनः सुग्रीवो लक्ष्मणाग्रजे वैरस्य कारणम् तत्त्वमाख्यातुमुपचक्रमे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 8मः सर्गः।